व्रत जप नियम तपः स्वाध्याय क्रतुदया दम दान विशिष्टानां सर्वेषां ब्राह्मणानां मनः समाधीयताम् समाहितमनसः स्मः प्रसीदन्तु भवन्तः प्रसन्नाः स्मः। ओम शांतिरस्तु ओम पुष्टिरस्तु ओम तुष्टिरस्तु ओम वृद्धिरस्तु ओम अविघ्नमस्तु ओम आयुष्यमस्तु ओम आरोग्यमस्तु ओम शिवं कर्मास्तु ओम कर्म समृद्धिरस्तु ओम वेद समृद्धिरस्तु ओम शास्त्र समृद्धिरस्तु ओम धन धान्य समृद्धिरस्तु ओम पुत्र पौत्र समृद्धिरस्तु ओम इष्ट संपदस्तु ओम अरिष्ट निरसनमस्तु ओम यत्पापं रोगम शुभम कल्याणं तत्दूरे प्रतिहितनमस्तु ओम यक्षेयस्तदस्तु उत्तरे कर्मणि निर्विघ्नमस्तु ओम उत्तरोत्तर महर हर अभिवृद्धिरस्तु उत्तरोत्तराः क्रियाः शुभाः शोभनाः संपद्यन्ताम् ओम तिथिकरण मुहूर्त नक्षत्र ग्रह लग्न संपदस्तु पात्रे उदकसेकः पात्रे ओम तिथिकरण मुहूर्त नक्षत्र ग्रह लग्नादिदेवताः प्रीयन्ताम् ओम तिथिकरणे समुहूर्ते सनक्षत्रे सग्रहे साधिदेवते प्रीयेताम् ओम दुर्गा पांचाल्यो प्रीयेताम् ओम अग्निपुरोगा विश्वे देवाः प्रीयन्ताम् ओम इंद्रपुरोगा मरुद्गणाः प्रीयन्ताम् ओम माहेश्वरी पुरोगा उमा मातरः प्रीयन्ताम् ओम अरुन्धती पुरोगा एकपत्न्यः प्रीयन्ताम् ओम विष्णुपुरोगाः सर्वे देवाः प्रीयन्ताम् ओम ब्रह्मपुरोगाः सर्वे वेदाः प्रीयन्ताम् ओम ब्रह्म च ब्राह्मणाश्च प्रीयन्ताम् ओम श्री सरस्वत्यो प्रीयेताम् ओम श्रद्धा मेधे प्रीयेताम् ओम भगवती कात्यायनी प्रीयेताम् ओम भगवती माहेश्वरी प्रीयताम् ओम भगवती रिद्धिकरी प्रीयताम् ओम भगवती सिद्धिकरी प्रीयताम् ओम भगवती पुष्टिकरी प्रीयताम् ओम भगवती तुष्टिकरी प्रीयताम् ओम भगवन्तो विघ्नविनायकौ प्रीयेताम् ओम सर्वाः कुलदेवताः प्रीयन्ताम् ओम सर्वाः ग्रामदेवताः प्रीयन्ताम् बहिः ओम हताश्च ब्रह्मद्विषः ओम हताश्च परिपन्थिनः ओम हताश्च विघ्नकर्तारः ओम शत्रवः पराभवं यान्तु ओम शाम्यन्तु घोराणि ओम शाम्यन्तु पापानि ओम शाम्यन्त्वीतयः पुनः पात्रे ओम शुभानि वर्धन्ताम् ओम शिवा आपः सन्तु ओम शिवा ऋतवः सन्तु ओम शिवा ओषधयः सन्तु ओम शिवा नद्यः सन्तु ओम शिवा गिरयः सन्तु ओम शिवा अथितयः सन्तु ओम शिवा अग्नयः सन्तु ओम शिवा आहुतयः सन्तु ओम अहोरात्रे शिवे स्याताम् ओम निकामे नः वरजन्योपरेखतु फलवत्यो न ओषधयः पच्यन्ताञ्जो गक्षेमो नः कल्पताम् ओम शुक्रांगारक बुध बृहस्पति शनिश्चर राहुकेतु सोमसहिता आदित्यपुरोगाः सर्वे ग्रहाः प्रीयन्ताम् ओम भगवान् नारायणः प्रीयताम् ओम भगवान् पर्जन्यः प्रीयताम्
ॐ भगवान् स्वामी महासेनः प्रीयताम्। ॐ पुरोनुवाक्यया यत्पुण्यं तदस्तु। ॐ याज्यया यत्पुण्यं तदस्तु। ॐ वषट्कारेण यत्पुण्यं तदस्तु। ॐ प्रातः सूर्योदये यत्पुण्यं तदस्तु। ॐ पुण्याः कालान् वाचयिष्ये। ॐ वाच्यतां मा। ब्राह्म्यं पुण्यं महद्यच्च सृष्ट्युत्पादनकारकं वेदवृक्षोद्भवन्नित्यं तत्पुण्याहं ब्रुवन्तु नः। भूब्राह्मणाः मह्यं सकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनमपेक्षमाणाय मया क्रियमाणस्य ग्रहशान्त्याख्यस्य कर्मणः पुण्याहं भवन्तो ब्रुवन्तु। ॐ अस्तु पुण्याहम्। ॐ अस्तु पुण्याहम्। ॐ अस्तु पुण्याहम्। ॐ पुनन्तु मा देवजनाः पुनन्तु मनसा धियः। पुनन्तो विश्वा भूतानि जातवेदः पुनीहि मा। पृथिव्यामुद्धृतायान्तु यत्कल्याणं पुराकृतं ऋषिभिः सिद्धगन्धर्वैस्तत्कल्याणं ब्रुवन्तु नः। भूब्राह्मणाः मह्यं सकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनमपेक्षमाणाय मया क्रियमाणस्य ग्रहशान्त्याख्यस्य कर्मणः कल्याणं भवन्तो ब्रुवन्तु। ॐ अस्तु कल्याणम्। ॐ अस्तु कल्याणम्। ॐ अस्तु कल्याणम्। ॐ जथेमां वाचं कल्याणीमावदानि जनेभ्यः ब्रह्मराजन्याभ्यागुशूद्राय चार्जाय च स्वाय चारणाय च प्रियो देवानां दक्षिणायै दातुरिह भूयासमयं मे कामः समृद्ध्यतामुपमादो नमतु। ॐ सागरस्य यथा वृद्धिर्महालक्ष्म्यादिभिः कृता सम्पूर्णा सुप्रभावा च तां च ऋद्धिं ब्रुवन्तु नः। भूब्राह्मणाः मह्यं सकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनमपेक्षमाणाय मया क्रियमाणस्य ग्रहशान्त्याख्यस्य कर्मणः ऋद्धिं भवन्तो ब्रुवन्तु। ॐ कर्मऋध्यताम्। ॐ कर्मऋध्यताम्। ॐ कर्मऋध्यताम्। ॐ सतरस्य ऋद्धिरस्य गन्मज्ज्योतिरमृता अभूमा देवं पृथिव्या अधियारुहामा वेदामदेवान् स्वरज्योतिः। स्वस्तिस्तु या विनाशाख्या पुण्यकल्याणवृद्धिदा विनायकप्रिया नित्यं तां च स्वस्तिं ब्रुवन्तु नः। भूब्राह्मणाः मह्यं सकुटुम्बिने महाजनान् नमस्कुर्वाणाय आशीर्वचनमपेक्षमाणाय मया क्रियमाणस्य ग्रहशान्त्याख्यस्य कर्मणः स्वस्तिं भवन्तो ब्रुवन्तु। ॐ आयुष्यमते स्वस्तिः। ॐ आयुष्यमते स्वस्तिः। ॐ आयुष्यमते स्वस्तिः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा वृषभावेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। समुद्रमथनाज्जाता जगदानन्दकारिका हरिप्रिया च माङ्गल्या तां श्रियं च ब्रुवन्तु नः। भूब्राह्मणाः मह्यं सकुटुम्बिने महाजनान् नमस्कुर्वाणाय
आशीर्वचनमपेक्षमाणाय मया क्रियमाणस्य ग्रहशान्त्याख्यस्य कर्मणः श्रीरस्त्विति भवन्तो ब्रुवन्तु। ॐ अस्तु श्रीः ॐ अस्तु श्रीः ॐ अस्तु श्रीः। ॐ मनसः काममाकुतिं वाचः सत्यमशीय पशूनाग्गुरूपमन्नस्य रसो यशः श्रीः शयतां मयि स्वाहा। त्याश्रवादः कृतेऽस्मिन् पुण्याः वाचने न्यूनातिरिक्तो यो विधिः सौपविष्टब्राह्मणानां वचनात् श्रीमहागणपतिप्रसादाच्च सर्वः परिपूर्णोऽस्तु। अस्तु परिपूर्णः। अभिषेकः